अथ चतुर्दशोत्तरशततमः सर्गः। मन्दोदरीविलापः। तासां विलपमानानां तथा राक्षसयोषितां ज्येष्ठापत्नी प्रियाधीनां भर्तारं समुदैक्षताम्। तासां विलपमानानां तथा राक्षसयोषितां ज्येष्ठापत्नी प्रियादीनां भर्तारं समुदैक्षताम्। दशग्रीवं हतं दृष्ट्वा रामेण चिन्त्यकर्मणा पतिं मन्दोदरे तत्र कृपणा पर्यदेवयत्। ननु नाम महाभागा तव वैश्रवणानुजां क्रुद्धस्य प्रमुखे स्थातुं त्रस्त्यपि पुरन्दरः। ऋषयश्च महीदेवा गन्धर्वाश्च यशस्विनः ननु नाम तवोद्वेगात् चारणाश्च दिशो गताः। सत्वं मानुषमात्रेण रामेण युधि निर्जितः न व्यपत्रपसे राजन् किमिदं राक्षसर्षभा। कथं त्रैलोक्यमाक्रम्य श्रिया वीर्येण चान्वितम् अविशाख्यं जघानत्वां मानुषो वनगोचरः। मानुषाणां विषये चरतः कामरूपिणः विनाशस्तव रामेण संयुगे नोपपद्यते। न चैतत् कर्म रामस्य श्रद्धधामे च मुमुखे सर्वतः समुपेतस्य तव तेनाभिमर्शनम्। यदैव च जनस्थाने राक्षसे बहुभिर्वृतः खरस्तव हतो भ्राता तथैवासो न मानुषः। यदैव नगरीं लङ्कां दुष्प्रवेशां सुरैरपि प्रविष्टो हनुमान् वीर्यात् तदैव इतिथा वयम्। यदैव वानरैर्घोरैर्बद्धः सेतुमहार्णवे तदैव हृदयेनाहं शङ्के रामममानुषम्। अथवा रामरूपेण कृतान्तः स्वयमागतः मायां तव विनाशायां विधाय प्रतितर्किताम्। अथवा वासवेन त्वं दर्शितोऽसि महाबलां वासवस्य कुतः शक्तिस्त्वां द्रष्टुमपि संयुगे। व्यक्तमेषा महायोगी परमात्मा सनातनः अनादिमध्यनिधनो महतः परमो महान्। तमसः परमो धाता शङ्खचक्रगदाधरः श्रीवत्सवक्षा नित्यश्रीरजय्यः शाश्वतो ध्रुवः। मानुषं वपुरास्ताय विष्णुः सत्यपराक्रमः सर्वैः परिवृतो देवैर्वानरत्वमुपागतैः। सर्वलोकेश्वरः साक्षाल्लोकानां हितकाम्ययां स राक्षसपरिवारं हतवांस्त्वां महाद्युतिः। इन्द्रियाणि पुरा जित्वा जितं त्रिभुवनं त्वया सरद्भिरिव तद्वैरम् इन्द्रियैरेव निर्जितः। क्रियतामविरोधश्च राघवेणेति यन्मयाम् उच्यमानो न गृह्णासि तस्येयं व्युष्टिरागता। अकस्माच्छाभिकामोऽसि सीतां राक्षसपुङ्गवाम् ऐश्वर्यस्य विनाशाय देहस्य स्वजनस्य च। अरुन्धत्या विशिष्टां तां रोहिण्याश्चापि दुर्मते सीतां दर्शयतामान्यां
त्वया ह्यसदृशं कृतं। वसुधायाश्च वसुधां श्रियः श्रीं भर्तृवत्सलां सीतां सर्वानवद्याङ्गीमरण्ये विजने शुभाम् आनयित्वा तु तां दीनां छद्मनात्मस्वदूषणाम् अप्राप्य चैव तं कामं मैथिली सङ्गमे कृतम्। पतिव्रताया तपसा नूनं दग्धोऽसि मे प्रभो तदैव यन्न दग्धस्त्वं दर्शयं तनुमध्यमाम्। देवा बिभ्यति ते सर्वे सेन्द्राः साग्निपुरोगमाः अवश्यमेव लभते फलं पापस्य कर्मणः। घोरं पर्यागते काले कर्ता नास्त्यत्र संशयः शुभकृत् शुभमाप्नोते पापकृत् पापमश्नुते। विभीषणः सुखं प्राप्तस्त्वं प्राप्तः पापमीदृशम् सन्त्यन्या प्रमदास्तुभ्यं रूपेणाभ्यधिकास्ततः। अनङ्गवशन्मापन्नस्त्वं तु मोहान्न बुध्यसे न कुलेन न रूपेण न दाक्षिण्येन मैथिली। मयाधिका वा तुल्या वा त्वं तु मोहान्न बुध्यसे सर्वथा सर्वभूतानां नास्ति मृत्युरलक्षणः। तव तावदयं मैथिलीकृतलक्षणः सीतानिमित्तजो मृत्योस्त्वया दूरादुपाहृतः। मैथिली सह रामेण विशोका विहरिष्यति अल्पपुण्या त्वहं घोरे पतिता शोकसागरे। कैलासे मन्दरे मेरौ तथा चैत्ररथे वने देवोद्यानेषु सर्वेषु विहृत्य सहिता त्वया। विमेनानुरूपेण यां यतुलया श्रिया पश्यन्ति विविधान् देशान् तां चित्रस्रगम्बरा। वंशिता कामभोगेभ्यः सास्मि वीरवदात्तवां सैवान्येवास्मि संवृत्ता धिग्राज्ञां चञ्चलाष्ट्रियः। हा राजन् सुकुमारन्ते सुभ्रुसुत्व सुमुन्नसं कान्तिश्रेद्युतिभिस्तुल्यम् इन्दुपद्मादिवाकरैः। किरीटकूटोज्ज्वलितं ताम्रास्यं दीप्तकुण्डलं मदव्याकुललोलाक्षं भूत्वा यत्पानभूमिषु। विविधस्रग्धरं चारु वल्गुस्मितकथं शुभं तदेवाद्य तवेदं हि वक्रं न भ्राजते प्रभो। रामसायकनिर्भिन्नं सिक्तं रुधिरविस्रवैः विशीर्णमेदुमस्तिष्कं रूक्षं चन्दनरेणुभिः। पश्चिमा मे सम्प्राप्ता दशा वैधव्यकारिणी या मया सेन्न सम्बुद्धा कदाचिदपि मन्दयां। पिता दानवराजो मे भर्ता मे राक्षसेश्वरः पुत्रो मे शक्रनिर्जेता इत्येवं गर्विता वृषम्। दृप्तारिमर्दनाः शूराः प्रख्यातबलपौरुषाः अकुतश्चिद्भयानाथा ममेत्यासीन्मतिर्दृढा। तेषामेवं प्रभावाणां युष्माकं राक्षसर्षभां कथं वयमसम्बुद्धं मानुषादेदमागतम्। स्निग्धेन्द्रनीलनीलन्तो प्रांशुशैलोपमं महत् केयोराङ्गदवैदूर्य
मुक्तादामस्त्रगोज्ज्वलम् कान्तं विहारेष्वधिकं दीप्तं सङ्ग्रामभूमिषु भात्याभरणबाभिर्यद्विद्युद्भिर्वक्तो यदः तदेवाद्य शरीरं ते तीक्ष्णैर्नैकैः शरैश्चितं पुनर्दुर्लभसंस्पर्शं परिष्वक्तुं न शक्यते स्वाविदः शललैर्यद्वद् बाणैर्लग्नैर्निरन्तरम् स्वर्पितैर्मर्मसदृशं सञ्छिन्नस्नायुबन्धनम् खितौ निपतितं राजन् शावं रुधिरसच्छवि वज्रप्रहाराभिहतो विकीर्णैव पर्वतः हा स्वप्नः सत्यमेवेदं त्वं रामेण कथं हतः त्वं मृत्योरपि मृत्युस्याः कथं मृत्युवशं गतः त्रैलोक्यवसुभोक्तारं त्रैलोक्योद्वेगदं महत् जेतारं लोकपालानां क्षेप्तारं शङ्करस्य च दृप्तानां निगृहीतारामाविष्कृतपराक्रमं लोकक्षोभयितारं च नादयेभूतविराविणम् ओजसा दृप्तवाक्यानां वक्तारं रिपुसन्निधौ स्वयूथभृत्यवर्गाणां गोप्तारं भीमविक्रमम् हन्तारं दानवेन्द्राणां यक्षाणां च सहस्रशः निवातकवचानां च निगृहीतारमीश्वरम् नैकयज्ञविलोप्तारं त्रातारं स्वजनस्य च धर्मव्यवस्थाभेत्तारं मायास्रष्टारमाहवे देवासुरनृकन्यानां माहर्तारं ततस्ततः शत्रुस्त्रीशोकदातारं नेतारं स्वजनस्य च लङ्काद्वीपस्य गोप्तारं कर्तारं भीमकर्मणाम् अस्माकं कामभोगानां दातारं पृथिनां वरम् एवं प्रभावं भर्तारं दृष्ट्वा रामेण पातितं स्थिरास्मि या देहमिमं धारयामि हतप्रिया शयनेषु महार्घेषु शयित्वा राक्षसेश्वरा एकस्मात् प्रसुप्तोऽसि धरण्यां रेणुपाटलः यदा वेत्तनयः शस्तो लक्ष्मणेनेन्द्रजद्युधि तदास्म्यभिहता तीव्रम् अद्यस्त्वस्मिन्निपातिता नाहं बन्धुजनैर्हीना हीना नाथेन तु त्वया विहीना कामभोगैश्च शोचस्ये शाश्वते समोऽहम् प्रपन्नो दीर्घमध्वानं राजन्नद्य सुदुर्गमं नयमामपि दुःखार्तां न जीविष्ये त्वया विना कस्मात् त्वं मां विहायेह कृपणां गन्तुमिच्छसे दीनां विलपितैर्मन्दां किं वा मां नाभिभाषसे दृष्ट्वा न खल्वसि क्रुद्धो मामिहानवकण्ठितां निर्गतां नगरद्वारात् पद्भ्यामेवागतां प्रभो पश्येष्टदाराधारांस्ते भ्रष्टलज्जावकुण्ठितान् बहिर्निष्पतितान् सर्वान् कथं दृष्ट्वा न कुप्यसे अयं क्रीडा सहायस्ते नाथो लालप्यते जनः न चैनमाश्वासयसे किं वा न बहुमन्यसे या त्वया विधवा राजन् कृता नैकाः कुलस्त्रियः पतिव्रता धर्मपरा गुरुशुश्रूषणे रताः
ताभिः शोकाभितप्ताभिः शप्तः परवशं गतः त्वया विप्रकृताभिर्यत्तदा शप्तं तदा गतम् प्रवादः सत्य एवायं त्वां प्रति प्रायशो नृपा पतिव्रतानां नाकस्मात् पतन्त्यष्ट्रूणि भूतले कथञ्च नाम ते राजन् लोकानाक्रम्य तेजसां नारी चौर्यमिदं क्षुद्रं कृतं शौण्डीर्यमानिनाम् अपनीयाष्ट्रमाद्रामं यन्मृगच्छद्मना त्वया आनीता रामपत्नी सा तत्ते कातर्यलक्ष्मणम् कातर्यञ्च न ते युद्धे कदाचित् संस्मराम्यहं तत्तु भाग्यविपर्यासान्नूनं ते पक्वलक्षणम् अतीतान्नागतार्थज्ञो वर्तमानविचक्षणः मैथिलीमाहृतां दृष्ट्वा ध्यात्वा निःश्वस्य चायतम् सत्यवाक् महाबाहो देवरो मे यदब्रवीत् सोऽयं राक्षसमुख्यानां विनाशः पर्युपस्थितः कामक्रोधसमुत्तेनां व्यसनेन प्रसंगिनो निर्वृत्तस्त्वत्कृतेनर्थः सोऽयं मूलहरो महान् त्वया कृतमिदं सर्वं अनाथं रक्षसां कुलं न हि त्वं शोचितव्यो मे प्रख्यातबलपौरुषः स्त्रीस्वभावात् तु मे बुद्धिः कारुण्ये परिवर्तते सुकृतं दुष्कृतं च त्वं गृहीत्वा स्वां गतिं गतः आत्मानमनुशोचामि त्वद्वियोगे न दुःखिता सुहृदां हितकामानां न श्रुतं वचनं त्वया भ्रातॄणां चापि कार्त्स्नेन हितमुक्तं त्वया नघा हे त्वर्थयुक्तं विधिवत् श्रेयस्करमदारुणम् विभीषणेनाभिहितं न कृतं केतुमत्वया मारीचकुम्भकर्णाभ्यां वाक्यं मम पितुस्तथा न श्रुतं वीर्यमत्तेन तस्येदं फलमीदृशं नीलजेमूतसङ्काशा पीताम्बरशुभाङ्गदा स्वगात्राणि विनिक्षिप्य किं शेषे रुधिराप्लुतः प्रसुप्त इव शोकार्तां किं मां न प्रतिभाषसे महावीर्यस्य दक्षस्य संयुगेष्वपलायिनः यातु दानस्य दौहित्रा किंच मां नाभ्युदीक्षते उत्तिष्ठोत्तिष्ठ किं शेषे प्राप्ते परिभवे नवे अद्य वै निर्भयालङ्कां प्रविष्टाः सूर्यरश्मयः येन सूदयसे शत्रून् समरे सूर्यवर्चसा वज्रो वज्रधरस्येव सोऽयन्ते सततार्चितः रणे शत्रुप्रहरणो हेमजालपरिष्कृतः परिघो व्यवकीर्णस्ते बाणैच्छिन्नः सहस्रधा प्रियामिवोपगुह्यत्वं शेषे समरमेदिनीम् अप्रियामिव कस्माच्च मां नेच्छस्य विभाषितुम् दिगस्तु हृदयं यस्यां ममेदं न सहस्रधा त्वयि पञ्चत्वमापन्ने फलते शोकपीडितम् इत्येवं विलपन्त्येव बाष्पव्याकुललोचना स्नेहावस्कन्नहृदयां देवी मोहमुपागमत् कश्मलाभिहता सन्नां बभौ सा रावणोरसी
सन्ध्यानुरक्ते जलदे दीप्ता विद्युदिवासिते तथागतां समुत्पत्त्यां सपत्न्यस्ताभृशातुराः पर्यवस्थापयामासु रुदन्त्यो रुदतीं वृषम् न ते सुविदिता देवी लोकानां स्थितिरध्रुवा दशाविभागपर्याये राज्ञां चञ्चलया श्रिया इत्येवमुच्यमाना सा सशब्दं प्ररुरोधः स्नापयन्ते त्वभिमुखौ स्तनावस्राम्बुविस्रवैः एतस्मिन्नन्तरे रामो विभीषणमुवाचः संस्कारः क्रियतां भ्रातुः श्रेयश्चैता निवर्तयाम् तं पृष्ठितस्ततो रामं श्रुतवाक्यो भीषणः विमृश्य बुद्ध्या ब्रह्मज्ञो धर्मार्थसहितं वचः रामस्यैवानुवृत्त्यर्थम् उत्तरं प्रत्यभाषतां त्यक्तधर्मव्रतं क्रूरं नृशंसमनृतं तथा नाहमर्घोऽस्मि संस्कर्तुं परदाराभिमर्शिनं भ्रातृरूपो हि मे शत्रुर्येष सर्वाहिते रतः रावणो नार्हते पूजां पूज्योऽपि गुरुगौरवात् नृशंसयति मां कामं वक्ष्यन्ति मनुजा भुवि श्रुत्वा तस्या गुणान् सर्वे वक्ष्यन्ते सुकृतं पुनः तच्छ्रुत्वा परमप्रीतो रामो धर्मभृतां वरः विभीषणमुवाचेदं वाक्यज्ञो वाक्यकोविदं तवापि मे प्रियं कार्यं तत्प्रभावाच्च मे जीवम् अवश्यन्तु क्षमं वाच्यो मया त्वं राक्षसेश्वराम् अधर्मान्नृतसंयुक्तः कामं त्वेषनिशाचरः तेजस्वी बलवान् शूरः संयुगेशो च नित्यशः शतक्रमुखैर्देवैः श्रूयते न पराजितः महात्मा बलसम्पन्नो रावणो लोकरावणः मरणान्तानि वैराणि निवृत्तं न प्रयोजनम् क्रियतामस्य संस्कारो ममाप्येष यथा तवा त्वत्सकाशाद्दशग्रीवः संस्कारं विधिपूर्वकम् प्राप्तुमर्हति धर्मज्ञा त्वं यशो भविष्यति राघवस्य वचः श्रुत्वा त्वरमाणो विभीषणः संस्कारेणानुरूपेण योजयामास रावणं चितां चन्दनकाष्ठानां पद्मकोशीरसंवृतां ब्राह्म्या संवेशयां चक्रो राङ्कभास्तरणावृतां वर्तते वेदविहितो राज्ञो वै पश्चिमः क्रतुः प्रचक्रो राक्षसेन्द्रस्य पितृमेधमनुक्रमं वेदिं च दक्षिणप्राच्यां यथास्थानं च पावकं पृषदाज्येन सम्पूर्णं स्रुवं स्कन्धे प्रचिक्षुपुः पादयोः शकटं प्रादुरन्तरोर्वोरुलोखलम् दारुपात्राणि सर्वाणि अरणिं चोत्तरारणिं दत्त्वा तु मुसलं चान्यद्यथास्थानं विचक्षणाः शास्त्रदृष्टेन विधिना महर्षिविहितेन च तत्र मेध्यं पशुं हत्वा राक्षसेन्द्रस्य राक्षसाः परिस्तरणिकां राज्ञो घृताक्तां समवेशयन् गन्धैर्माल्यैरलङ्कृत्य रावणं दीनमानसाः विभीषणसहायास्ते
वस्त्रैश्च विविधैरपि लाजैश्चावकिरन्ति स्म बाष्पूर्णमुखास्तदा ददौ च पावकं तस्य विधियुक्तं विभीषणः स्नात्वा चैवार्द्रवस्त्रेण तिलान् दोर्वाभिमिष्टितान् उदकेन च सम्मिष्ट्रान् प्रदाय विधिपूर्वकं प्रदाय चोदकं तस्मै मूर्ध्ना चैनं दमस्य च ताः स्त्रियोऽनुनयामासां सान्त्वमुक्त्वा पुनः पुनः गम्यतामिति ताः सर्वां विविशोर्नगरं तदा प्रविष्टासु च सर्वासु राक्षसीशो भीषणः रामपार्श्वमुपागम्य तदा तिष्ठद्विनीतवत् रामोऽपि सह सैन्येन स सुग्रीवः स लक्ष्मणः हर्षं लेभे रिपं हत्वा यथा वृत्रं शतक्रतुः रामोऽपि सह सैन्येन स सुग्रीवः स लक्ष्मणः हर्षं लेभे रिपं हत्वा यथा वृत्रं शतक्रतुः। इति श्रीमद् रामायणे युद्धकाण्डे 14-तमः सर्गः। श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। ओम्।